ॐ नमो भगवते वासुदेवाय अथ पञ्चदशोऽध्याय श्रीभगवानुवाच ऊर्ध्वमूलमदं शाकं अस्वस्थं प्रारुरव्ययं छन्दाशियस्य परिणानि अस्तवेदतवेदवे अधस्तोध्वं प्रसृतातस्य शाखा गुणप्रवीता विषयप्रवाला अधश्च मूलानुसन्ततानि कर्मानुबन्दिनि मनु शलोके रूपमशेय ततोपलभ्यते नान्तो न चान्दी न च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलम् असङ्गशस्त्रे न चिन्वा तत पद तत्परीव यी भूय तमे चाज पुषं प्रभदे यत प्रवृति प्रसुता पुराणी निर्मा मोहाजित संगदोषात्मन विनृत काम द्वंदे विमुक्ता सुख दुख ग्य मूटा पदम व्ययंत न तब्दाय से सूर्यो न च न पावक यदगत्वा न तदा वदामः परमं मम मा। मम वासो जीवलोके जीवभूतसनातन मनः निन्द्याणि निन्द्यानि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्छा तु कामीश्वर गृही त्वेतानि वायुगन्धानि वा सोतचक्षुष्स्पर्शनं च रसनं ग्राणमेव च अधिष्ठाय मनषायं विशयानोपशेवते उत्कामं शीतं वापि भुज्ञानं वा गुणामितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनं स्वयनं पश्यन्त यतन्तो यतन्तोषेकृतात्मानं नयनं पश्यन्त चेद यदादित्यगतं द्वितीयगतं तेजो जग तते किल न चग्न मशी चग्ने जो तते जो विधि मामक का। काम विच जूता तारा म स मोजसा पुष्पा चौदशी अहम विश्वा नो भूवा प्राणावान समायुक्तं पञ्चाम्यत्तं चतूरविदं सर्वस्य चाहं यदिशा निविष्टो मत स्मति ज्ञानमपोहनं च वेदेषु सर्वे वयहमेव वेदो वेदांतकुदेविदे चाह द्वामिको पुरुषो लोके सरस राय चर सर्वाणी भूतानी कुटोक्ष सर उच्यते उत्तम पुरुष वन्य परमाते युदाहते यो लोक विश्व विभत यस्मति तो हम अक्षरादि चोतम अतस्म लोक वेदे चथित पुरुषोत्तम यो मे सूढ़ो जानती पुरुषोत्तम सर्वेदी मं सर्वेन पार ભારત ગૃહિતા શાસ્ત્રિદ મુક્ત મયાદ એ તદ્દુત્બોધિમાન સૂત્ર ભારત ઓમ ત્રીમ્ભગી સ્વપ્ન બ્રહ્મ વિદ્યા યોગ શાસ્ત્ર શ્રીકૃષ્ણ અર્જુન સોમ પુરુરોત્તમ યોગ નામ પંચદશ અધ્યાય સંપૂર્ણ શ્રીકૃષ્ણ અર્પણમસ્ત અથ પંચદશો અધ્યાય સંપૂર્ણ